गोविंदाय नमो नमः। ऊर्ध्वमूल मदाशाख मश्वत्थं प्राहुराव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवे अधाश्च चोर्धं प्रसृतास्य शाखा गुणा प्रवृद्धा दिशय प्रभाला अधाश्च मूलान्यनुसन्ततानि कर्मानुबन्धे मनुष्यलोके न रूपमस्येह ततो परभ्यते नान्तो न चादिर्न च संप्रतिष्ठा अस्वस्थमेनं सुविरूढमूल वसङ्गशस्त्रेण दृढेन चित्वा तदः पदं तत्परिमार्गितव्यं यस्मिन् गता नारिवर्तन्ति भूयः तमेव पुरुषं प्रपद्ये यतः प्रवृत्ते प्रसृता पुराणि निर्मानमोहाचित्तसङ्गदोषा आध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गे गच्छन्त्यमूढा परमाव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पापकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूता सनातनः मनः शशानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाभ्युत्क्रामतीश्वरः रहित्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपदेवते उत्क्रामन्तं स्थितं वापि भुञ्जानां बाहुरान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यदन्तो योगिनश्चैनं पश्यन्तात्मन्यवस्थितं यदन्तो व्यक्तात्मानो नैनं पश्यन्ति चेतसा यदा दीर्घगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नो तदेजो वेद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा उष्णामि चौषधि सर्वा सोमो भूत्वा रसात्मक अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचामण्यं च दुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव भेद्यो वेदान्तकृतेदभिदेव चाहं द्वाभिमो पुरुषो लोके सरश्चाक्षर एव च सरः सर्वाणि भूतानि भूतस्तोक्षर उच्यते उत्तमः पुरुषस्कन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य विवर्तव्यय ईश्वरः यस्माच्छरमतीतोह मच्छरा
तेजोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवम सम्मूढो जानाति पुरुषोत्तमम् सर्वविद् भजति माम् सर्वभावेन भारत इति गुह्यतमं शास्त्र मिदमुक्तं मया नख एतद्बुद्ध्या बुद्धिमान् स्यात् कृतकृतश्च भारत कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय